सर्वेभ्यो नमः। क्षम्यताम्, प्रविधिकारणात् अयं विलम्बो जातः, अतः तदर्थं पुनः भवतः सर्वान् क्षामये। संस्कृतभारत्याः जयपुरप्रान्त्येन आयोजितायाम् अस्यां रामगुणकथायां सर्वेषां भवतां स्वागतं सुस्वागतं। भवद्भिः सर्वैः गतायाम् अपि कथायां यः सहभागः कृतः सः नूनम् अभिनन्दनार्हः, उत्साहवर्धकश्च। तदर्थमहं कार्तज्ञं व्याहरामि। इतः परं साक्षात् विषयमेव अवगाहे। श्रीरामायणशास्त्रं, रामायणमहाकाव्यम् एव श्रीरामचन्द्रगुणवैभवप्रख्यापनपरम्। रामचन्द्रस्य गुणाः एव विस्तरेण अत्र प्रतिपाद्यन्ते। रामायणस्य प्रारम्भः एव कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः इत्यादि क्रमेण गुणप्रश्नद्वारा एव रामायणप्रारम्भः जातः। तत्र भगवता वाल्मीकिना भगवान् नारदः गुणाः पृष्टाः, न तु व्यक्तिविशेषः पृष्टः। तादृशानां पृष्टानां गुणानाम् आश्रयतया रामः उपदिश्यते भगवता नारदेन। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवः इत्यादि क्रमेण अनन्तरं रामचरितं गीयते। अत्र अस्माभिः द्रष्टव्यं गुणप्रश्नक्रमे कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् इति प्रथमः प्रश्नः। अत्र गुणवत्ता का? भगवता वाल्मीकिना गुणसामान्यविषयकः अयं प्रश्नः कृतः वा, गुणविशेषविषयकः अयं प्रश्नः कृतः वा इति विचारणीयं। यदि गुणसामान्यविषयकः एव प्रश्नः कृतः स्यात् तर्हि बहवो दुर्लभाश्चैव ये त्वया कीर्तिताः गुणाः, बहवः गुणाः इति गुणबाहुल्यं यदुक्तं तत्कथं सङ्गच्छताम्। अतः गुणसामान्यं गुणशब्देन पृच्छ्यते चेत् त्वया पृष्टः गुणः बहुविधः वर्तते, इमे गुणाः सम्भवन्ति इति वक्तुं शक्यते। परन्तु गुणवान् शब्दस्य निर्वाहक्रमे अस्माकं पूर्वाचार्यैः आदृतः क्रमः भिन्नः। अस्मिन्नेव प्रसङ्गे एकं पद्यं स्मरामि। भगवद्यामुनाचार्याणां वशीवदान्यो गुणवान् ऋजुःशुचिः मृदुर्दयालुर्मधुरस्थिरः समः कृती कृतज्ञः समस्तकल्याणगुणामृतो दधिः इति कश्चित् श्लोकः स्तोत्ररत्ने। तत्र वशीवदान्यो गुणवान् ऋजुःशुचिः इति वशित्वगुणस्य वदान्यत्वगुणस्य कथनानन्तरं गुणवत्वम् इति कश्चित् गुणः उच्यते, उपदिश्यते आचार्यैः। तत्र व्याख्यानक्रमे कोऽयं गुणवत्वगुणः इति पृष्ट्वा अयं गुणः सर्वगुणसम्राट् गुणः, कश्चित् सौशील्याख्यः गुणः इति टीकाकारैः निरूढं। तथैव वाल्मीकिरामायणे अपि भूषणटीकायां कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् इत्यत्र अत्र प्रयुक्तः गुणशब्दः न गुणसामान्यवाची किन्तु गुणविशेषवाची, स च गुणः सौशील्यम् इति निरूढं गोविन्दराजैः अपि। अतः तेषां निर्वाहक्रमम् अनुरुध्य भगवतः गुणवत्वम् अद्य अनुभवामः, नाम सौशील्याख्यं गुणं वयम् अनुभवामः। इदानीं सौशील्याख्यः गुणः कः इति
वक्तव्यम्। अयं गुणः शीलगुणः इत्यपि आख्यायते, अयमेव गुणः सौशील्यं गुणः इत्यपि आख्यायते। शीलः क एषः तव हन्तदयैकसिन्धो क्षुद्रे पृथक् जनपदे जगदण्डमध्ये क्षोदीयसोऽपि हि जनस्य कृते कृतीत्वम् अत्रावतीर्य ननु लोचनगोचरो भूः इति अतिमानुषस्तवे किञ्चित् पद्यं। कीदृशं सौशील्यम् इदं कोऽयं गुणः इति आश्चर्यान्वितः सन् पृच्छति अयमाचार्यः। अत्र इदानीम् अस्माभिः वक्तव्यं कोऽयं सौशील्यगुणः इति। तत्र टीकासु लिख्यते महतः मन्दैः सह नीरन्ध्रेण संश्लेषस्वभावः सौशील्यम् इति। विवृणोमि। महान्तः पुरुषाः भवन्ति रूपेण सौन्दर्येण विद्यया कुलेन पाण्डित्येन मेधया प्रभुत्वेन अधिकारेण बलेन शौर्येण महान्तः जनाः भवन्ति। केचन तैरेव गुणैः हीनाः अपकृष्टाः निकृष्टाः भवन्ति। तादृशैः महद्भिः हीनैः साकं क्रियमाणः व्यवहारः यदि समानः स्यात् अयं मत्तुल्यः इति सर्वलोकसाक्षिकं यः क्रियमाणः व्यवहारः अस्मिन् मयि च ईषदपि तारतम्यं तरतमभावः नास्ति, उच्चावचभावः नास्ति। यथा अहं तथैव अयमपि वर्तते इति आत्मनः भावनां प्रख्यापयता जनेन क्रियमाणः यः व्यवहारः, तादृशस्य च व्यवहारस्य मूलभूता या भावना, सा भावना एव सौशील्यगुणः इति उच्यते। तन्नाम परस्य अपकर्षसहनम् इत्येव न, परस्य अपकर्ष अदर्शनम् इत्येव न, तस्मिन् आत्मनि इव उत्कृष्टत्वभावना। यथा अहं तथैव सः अपि इति या भावना वर्तते, स एव गुणः सौशील्याख्यः गुणः। अयञ्च गुणः यथा भगवती श्रीरामचन्द्रे शोभते राराष्टि, यङ्लुवन्त प्रयोगं विना अन्यः प्रयोगः न शोभते, अत्र अतिशयेन राजते। तथा अयं गुणः अन्यत्र कुत्रापि द्रष्टुम्, अन्यत्र भगवदवतारेषु द्रष्टुं न शक्यते। किञ्च अपरमपि किञ्चित् वक्तव्यम्। अयं सौशील्याख्यः गुणः भगवती रामभद्रे एव शोभते, भगवती एव शोभते, अन्यत्र न शोभते। कुतः? अपरत्र अयं गुणः असम्भाव्यः एव। यतः अस्य गुणस्य मूलमेव किं? महान् मन्देन सह नीरन्ध्रं व्यवहरति। रन्ध्रं नाम मध्ये व्यवधानं। तव मम च मध्ये यदन्तरं वर्तते ते अन्तरं संस्थाप्य कश्चित् व्यवहारः लोके प्रसिद्धः भवति, सर्वैरपि क्रियते। ग्याप् इति इंग्लिश् भाषायाम् उच्यते खलु, व्यवधानं मध्ये स्थाप्यते एव, रन्ध्रं स्थाप्यते, नीरन्ध्रं रन्ध्ररहिततया क्रियमाणः व्यवहारः सौशील्यमिति उच्यते महता मन्देन। परन्तु भगवन्तं व्यतिरिच्य अन्यः कः महान्? अन्यः महान् एव नास्ति। संसारे विद्यया उत्कृष्टः कश्चित् यदि विद्यया हीनेन साकं नीरन्ध्रं व्यवहरति चेत् तर्हि तस्य अन्यं गुणम् उत्कृष्टं दृष्ट्वैव व्यवहरति। विद्यां त्यक्त्वा विद्यां विहाय केचन अन्ये गुणाः तस्मिन् विद्याहीने पुरुषे स्युः। सज्जनता स्यात्, सत्यनिष्ठा स्यात्, अतः सः नीरन्ध्रं व्यवहरति विद्यया उत्कृष्टः। अतः सः यद्यपि विद्यया उत्कृष्टः परन्तु सत्यनिष्ठायां सज्जनतायां तेन व्यवह्रियमाणेन पुरुषेण हीनः एव वर्तते। अतः मनुष्येषु अयं गुणः न सम्भवति, अन्यत्र कुत्रापि जीवे न सम्भवति। भगवती एव सर्वतः उत्कृष्टत्वं वर्तते, सर्वथा उत्कृष्टत्वं वर्तते, सर्वैः गुणैः उत्कृष्टत्वं भगवती वर्तते। स भगवान् यदि हीनैः, सर्वथा हीनैः जीवैः साकं
निरन्ध्रं व्यवहरति तारतम्यम् अप्रदर्शयन् व्यवहरति चेत् तर्हि तत्र सौशील्याख्यः गुणः जृम्भते। अयञ्च गुणः रामभद्रे अस्ति इति वक्तव्यम्। अस्य गुणस्य निदर्शनं कुत्र भवति इति चरितव्याजेनैव द्रष्टुं शक्यते। भगवतः विवाहानन्तरं 12 समाः भगवान् अध्ययोध्यम् उवास। ततः परं पितुः दशरथस्य आज्ञानुसारं मातुः कैकेय्याः वचनेन सीता सौमित्री सखः वनम् आगच्छति। प्रथमे दिने तमसा तीरे रात्रिं यापयित्वा अन्यस्मिन् दिने स्यन्दनिकाख्यां नदीं तीर्त्वा गङ्गातटं प्राप्नोति भगवान्। अश्वाः सन्ति, सुमन्त्रः वर्तते, सौमित्रिः, भगवती, रामचन्द्रः। गंगातीरे प्राप्तः भगवान् शृङ्गिबेरपुरम् इति किञ्चित् नगरं, शृङ्गिबेरपुरम् इत्यपि नाम, शृङ्गबेरपुरम् इत्यपि नाम तस्य नगरस्य। द्वेधापि व्यवहारः दृश्यते। प्रसिद्धव्यवहारस्तु शृङ्गबेरपुरम् इत्येव। तत्सीम्नि आगतः भगवान् तत्रैव सुमन्त्रम् आदिश्य रथात् अवतीर्य प्रतीक्षते। काङ्क्षन् प्रतीक्षते, समागमम् आकाङ्क्षन् प्रतीक्षते। भगवतः आकाङ्क्षां बुद्ध्वा लक्ष्मणश्चिन्तयति। भगवान् राज्यम् अत्याक्षीत्, पितरौ अत्याक्षीत्, स्वप्रजाः अत्याक्षीत्। अत्र सर्वं त्यक्त्वा आगतः, गुरुवर्थे त्यक्तराज्यः, त्यक्तवैभवः, त्यक्त ऐश्वर्यः भगवान् अत्र गङ्गातीरे किं काङ्क्षन् कं प्रतीक्षते इति लक्ष्मणस्य जिज्ञासा। लक्ष्मणः चिन्तयति कं प्रतीक्षते इति। तत्र मुनि वेषधारिणौ भ्रातरौ, राजवेषे भगवती जानकी, राजोचितवेषे, सुमन्त्रः दूरे अञ्जलिं बद्ध्वा तिष्ठति। भगवान् पश्यन्नेव वर्तते। तदानीमेव भगवतः वाल्मीकेः वचनं, तत्र राजा गुहो नाम रामस्य आत्मसमः सखा निषादजात्यो बलवान् स्थपतिश्चेति विश्रुतः इति भगवतः वाल्मीकिः इदं पद्यं नितान्तं हृदयवेधकं वर्तते। तत्र राजा, सः राजा वर्तते, रञ्जयति। कं रञ्जयति? जगदण्डनाथं निखिलजगदण्डप्रभुं रामचन्द्रं रञ्जयति। अतः सः राजा। तत्र राजा गुहो नाम, अनन्तरं कथमस्ति वर्तते सः रामस्य आत्मसमः सखा। रामस्य यद् दिव्यात्मस्वरूपं, यद् वैभवं, तदनुकूलः तत्समः सखा वर्तते अयम् इति सोरस्ताडम् अयं मुनिः वाल्मीकिः कथयति। रामेण सह साम्यं कस्य वर्तते? न तत्समः न च अभ्यधिकः। श्रुतिरेव कथयति, ब्रह्मणा समः अपि कश्चिन्नास्ति, ब्रह्मणा तुल्यः अपि कश्चिन्नास्ति। निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः इति उपश्लोक्यते ईश्वरः। तस्य साम्यमपि कुत्रापि नास्ति, तदतिशयः अपि कुत्रापि नास्ति इति। तं भगवन्तं समक्षं स्थापयित्वा, समक्षं पश्यन्, निषादं च समक्षं पश्यन् ब्रह्मर्षिः, पुनः व्यवधानं जातं,
भवतः नाम किम् इति पृच्छ्यते, मम नाम उमेशः। अस्तु, अत्र इदानीं रामस्य आत्मसमत्वं, रामं भगवन्तं वयं त्यजामः, रामं दाशरथिं स्वीकुर्मः, दशरथराजपुत्रं स्वीकुर्मः, तदानीमपि रामस्य कृते दशरथस्य इयं पङ्क्तिः रूपौदार्यगुणैः पुंसां दृष्टिचित्तापहारिणम् इति वाल्मीकेः पङ्क्तिः। पुंसामपि दृष्टिं चित्तञ्च अपहरति, तादृशं विलक्षणं सौन्दर्यं वर्तते रामचन्द्रस्य। वने यदा प्रविष्टः दण्डकारण्ये तदा भगवान् वाल्मीकिः वर्णयति रूपसंहननं लक्ष्मीं सौकुमार्यं सुवेशतां ददृशुर्विस्मिताकाराः रामस्य वनवासिनः। वनवासिनः रामस्य विस्मिताकाराः रूपसंहननं ददृशुः, लक्ष्मीं ददृशुः, सौकुमार्यं ददृशुः, सुवेशतां ददृशुः। के ददृशुः? ऋषयः ददृशुः इति न, ऋषिपत्न्यः ददृशुः इत्यपि न, वनवासिनः। व्याघ्राः, सिंहाः, रासभाः, महिषाः, वनमहिषाः, मृगाः, हरिणाः, सर्वेपि वनवासिनः। वनवासः एव भगवत् परब्रह्मसाक्षात्कारयोग्यता वनवासः एव इतीव निरूपयन् वाल्मीकिः भगवान् कथयति वनवासिनः रामस्य सौन्दर्यं ददृशुः इति। तादृशं रामसौन्दर्यम् और अत्र निषादजात्यः तत्र सौन्दर्यं नास्ति, तस्य वर्णनम् इदानीं न कर्तव्यं। सौन्दर्येपि न समः, बलेपि न समः। अंगुल्यग्रेण तान् हन्याम् इच्छन् हरिगणेश्वर इति स्वयं भगवान् कथयति। सर्वानपि राक्षसान्, यक्षान्, गन्धर्वान्, किन्नरान्, देवान्, असुरान् अंगुलि अग्रेण एव अहं हन्तुं समर्थः इति भगवद्वाक्यमिदं विभीषणशरणागतेः प्राक्। अनन्तरं जातरोषस्य संयुगे, तत् पूर्वमेव प्रथमे एव रामायणे प्रथमे सर्गे एव यस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इति भगवान् वर्ण्यते। तादृशं बलं, तादृशं पराक्रमः भगवतः। अत्र कीदृशं बलं? शशकानां वधोपयोगी बलं, हरिणानां मारणोपयोगी बलं, महिषाणाम् आखेटोपयोगी बलं वर्तते। बलेपि महत् तारतम्यं वर्तते। तेजस्विता भगवन्तम् आगच्छन्तं वीक्ष्यैव ब्रह्मर्षयः स्वस्थानेभ्यः उत्तिष्ठन्ति, ऋषयः उत्तिष्ठन्ति। रावणः सर्वलोकरावणो रावणः अपि भगवतः तेजस्वित्वं वीक्ष्य किं कर्तव्य विमूढो भवति। तादृशं तेजस्वित्वं भगवतः सर्वथा तेजोहीनः अयं गुहः। कुलं वर्णनीयमेव नास्ति। सूर्यकुले, तत्रापि इक्ष्वाकुकुले, रघुकुले, काकुत्स्थकुले दशरथपुत्रत्वेन जन्मलेभे। गुहस्वामिनः जन्म कस्मिन् कुले इत्येव न ज्ञायते। भगवतः प्रज्ञा मेधा च उत्तरोत्तरयुक्तीनां वक्तावाचस्पतिर्यथा इति महतः विदुषः अपि सम्भ्रामयन् युक्तीनाम् आविष्कर्ता रामचन्द्रः। ऋषयः धर्मसंशयं रामचन्द्रनिकटम् आगत्य समादधुरिति वर्ण्यते। तादृशी मेधा, तादृशी प्रज्ञा अस्य निरक्षरकुक्षेः अस्य प्रज्ञा किं वर्णनीया। ऐश्वर्यं न प्रष्टव्यं। सीतेवानुगता लक्ष्मीः तस्य किन्नाम दुर्लभम् इति उपश्लोक्यमानस्य रामस्य यदैश्वर्यं, गुहस्य च यदैश्वर्यम्, ऐश्वर्यमेव नास्ति। भगवतः यत् आचारशीलत्वम् अयं तावत् शृङ्गबेरपुर अधिष्ठाता। नगरस्यैव नाम शृङ्गबेरपुरमिति, शृङ्गिबेरपुरम् इत्यपि। कः अर्थः तस्य? शृङ्गी नाम पशुः, शृङ्गिणः पशवः, वन्यपशवः। वन्यमहिषान्, हरिणान्, शृङ्गयुक्तान् तान् मारयित्वा तेषां चर्म सर्वं निष्कष्य तथा तच्छरीरं पुरस्य सीम्नि एव स्थापितं भवति। शृङ्गिणां पशूनां शरीरं, बेरं नाम शरीरं, शृङ्गिणां बेरमेव लक्षणं भवति तस्य पुरस्य। अतः तस्य पुरस्य नाम एव शृङ्गिबेरपुरम् इति। अतः तस्य कः आचारः
इति ते तन्नगर तद् ग्रामनाम्नैव ज्ञातुं शक्यते। सर्वथा रामेण सह साम्यं नास्ति। कथम् अयं वाल्मीकिः रामस्य आत्मसमसखा इति कथयति, कथं निर्भयं कथयति इति प्रश्नः। अयं वाल्मीकिः असत्यं वदति वा इति वक्तुं न शक्यते। अतः रामायणे प्रारम्भे एव न ते वाग् अनृता काव्ये काचिदत्र भविष्यति इति चतुर्मुखस्य भगवतः वरः वर्तते। यद्यद् वाल्मीकिना उच्यते तत्सर्वं सत्यं भवति इति। अतः एव वाल्मीकिमेव मनसि निधाय महाकवि भवभूतिः ऋषीणां पुनराद्यानां वाचम् अर्थोऽनुधावति इति वदति। यः वाल्मीकिः वदति तदेव सत्यं भवति। न ते वाग् अनृता काव्ये काचिदत्र भविष्यति इति वरः वाल्मीकेः। अतः वाल्मीकिः असत्यं, भगवान् वाल्मीकिः असत्यं जगाद इति उच्यते चेत् तत् साहसं, महत् साहसं वक्तुं न शक्यते। परन्तु साम्यम् अभिलक्ष्येत तर्हि तदपि नाभिलक्ष्यते। अतः कथं वक्तुं शक्यते रामस्य आत्मसमसखा इति। इदं तावत् महनीयैः एव निर्वाहः कर्तुं शक्यते एतादृशेषु स्थलेषु। अत्र उच्यते अत्रैव भगवतः सौशील्याख्यः गुणः प्रकटीभवति। भगवद्दृष्ट्या इदमुच्यते। भगवान् स्वयं कथयति मम साधर्म्यम् आगताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ते चेति भगवद्गीतासु भगवान् स्वयमेव वेदश्रुतिः स्वयमेव गायति परमं साम्यम् उपैति दिव्यम् इति। भगवान् बादरायणः स्वयं सूत्रयति भोगमात्र साम्यलिङ्गाच्च इति। इत्थं श्रुतिषु उपदिष्टं यत् साम्यं कस्य प्रकृतिवियुक्तस्य मुक्तस्य पुरुषस्य यत् भगवत्साम्यं तादृशं साम्यं भगवान् बद्धावस्थायामेव पश्यति। युद्धकाण्डानन्तरं तत्र युद्धं परिसमाप्य लङ्काविजयं प्राप्य प्रतिनिवर्तमानः भगवान् रामः गुहं परामृशन् कथयति मम आत्मसमसखा गुहो नाम इति तत्र स्मरति भगवान्। अनन्तरं भगवतः तादृशीं भावनां विजानन्नेव अयं महर्षिः भगवान् वाल्मीकिः भगवदभिप्रायेण रामस्यात्मसमसखा इति उक्तवान्, न स्वाभिप्रायेण। स्वाभिप्रायेण किं कथयति निषादजात्यो इति अनन्तरं वक्ष्यति। अयं यः गुणः अत्र प्रकटितः गुणः परकालसूरिणा अयं गुणः सम्यक् विवृतः स्वकीये प्रबन्धे। परकालसूरिरिति 12 सूरिषु परकालसूरिरिति अन्तिमः सूरिः आಳ್वार् नाम्ना प्रसिद्धाः सूरयः सन्ति द्राविडदेशेषु। तस्य सूरेः कश्चित् प्रबन्धः, तस्मिन् प्रबन्धे रामगुह समागमं स्मरन् भगवतः रामस्य उक्तीः अपि स्मरन् तस्य सूरेः काचित् गाथा वर्तते। तस्यां गाथायाम् अयं सूरिः कथयति भगवतः गुणम् इममेव गुणं सौशील्याख्यमेव गुणं वर्णयति। सौशील्याख्यं गुणं वर्णयन् प्रमुखतया अयं सूरिः इममेव प्रसङ्गं व्याहरति। ஏழையேதலன் கீழ்மகன் என்னாதிரங்கி மத்தவர்க்கு இன்னருள் சுரந்து மாழை மான்மட நோக்கி உன் தோழி உம்பி எம்பி என்னொழிந்திலை உகந்து தோழன் நீ எனக்கு இங்கொழி என்ற சொற்கள் வந்து அடியேன் மனத்திருந்திட ஆழிவண்ணா நின் அடியினை அடைந்தேன் அணிபொழில் திருவரங்கத்து அம்மானே इति प्रबन्धः श्रवणमङ्गलं भवति इति उक्तः। यद्यपि अस्य अर्थः सर्वैः न बुध्यते तथापि श्रवणेनैव मङ्गलं भवति इति उक्तम्। अत्र किं वर्ण्यते येळै गुहस्य परिचयः दीयते। येळै ज्ञानदरिद्रः सर्वथा ज्ञानशून्यः, ज्ञानमेव नास्ति। ज्ञानिनां खलु भगवान् ज्ञानित्वात्तमेव तं मतम् इत्येव खलु भगवान् उक्तवान्। ज्ञानदरिद्रेपि कथम् उच्यते एवं व्यवह्रियते भगवता। किमर्थमेवं ये व्यवह्रियते
ये दलन् सर्वथा योग्यतारहितः कीर्महन् भगवदपे अपेक्षया सर्वात्मना निकृष्टः एतत् सर्वं मनसि अकृत्वा अयं मत्तः निकृष्टः वर्तते इति अविजानन् तदेव भगवतः महती कृपा। अयं मत्तः निकृष्टः वर्तते इति भगवान् न स्मरति इत्येव महती कृपा। परन्तु ततोपि भगवान् किं करोति मत्तवर्कि इन्नरुळ् सुरन्त् ततोपि महतीं कृपां भगवान् चकार इति। कां कृपां करोति इति सः वर्णयति। इदानीं भगवान् कीदृशीं कृपां करोति इति। यदा गुहदेवः गुहस्वामी आगतः, गुहस्वामी इति व्यवह्रियते वैष्णवसम्प्रदाये, सोऽपि स्वामी इत्येव व्यवह्रियते। यदा गुहस्वामी आगतः भगवन्तं द्रष्टुं दूरतः पूर्वतः एव परिचयः वर्तते। अतः भगवान् लक्ष्मणेन साकं तदा वनम् आगत्य मृगयां करोति। यतः मृगया राजधर्मः। यतः ग्रामनिकटवर्तिषु वनेषु यदि वन्यमृगबाहुल्यं भवेत् चेत् तत्र ग्रामवासिनां कृते कष्टं स्यात्, तेषां कष्टाय भवेत्। वन्यमृगाः हरिणादयः अपि भवन्ति चेत् सस्यानि सर्वाण्यपि चरित्वा नाशयेयुः। दुष्टमृगाः व्यालाः हिंस्रकाः व्याघ्रादयः मृगाः ग्रामसमीपे वने आगच्छन्ति चेत् पशूनां भयं ग्रामवासिनां मनुष्याणामपि भयम्। अतः राजभिः तदा ग्रामसीमान्तवनेषु मृगया कर्तव्या। वन्यमृगाः दूरे वनमध्ये प्रेषणीयाः। अतः मृगयार्थं ग्रामसमीपवर्ति वनप्रदेशेभ्यः मृगान् वन्यमृगान् अपसारयितुं लक्ष्मणेन साकं भगवान् तदा वनमागच्छति। तदा गुहेन साकं परिचयः पूर्वमेव वर्तते। गुहेन पूर्वं श्रुतमस्ति भगवतः रामस्य मम मित्रस्य राज्याभिषेकसमयः इति। रामः सम्प्राप्तः इति श्रुत्वा ओहो मम महद्भाग्यं महत्सौभाग्यं, राजा भूत्वा राजकुमारो रामः रामभद्रः सर्वप्रथमं मामेव द्रष्टुमागतः, ओहो मयि महान् स्नेहः तस्य इति पूर्वमेव आर्द्रकर्णः गलितकर्णः भगवन्तं द्रष्टुम् आगतः गुहः, मां द्रष्टुम् आगतः राज्याभिषेकानन्तरम् इति। भगवान् गुहस्य प्रतीक्षां कुर्वन् गुहं प्रतीक्षमाणः तत्र उपविष्टः। गुहं दृष्ट्वा सद्यः भगवान् उत्तिष्ठति। उत्थाय स्वयं भगवान् धावति। एकाकी न धावति, लक्ष्मणमपि हस्ते गृहीत्वा धावति। ततो निषाधाधिपतिं दृष्ट्वा दूरादुपस्थितं, गुहः दूरतः एव तिष्ठन् अयं राजा, राजमर्यादां सोऽपि जानाति, अयं राजा वर्तते, निकटतः न गन्तव्यम् इति दूरादेव अञ्जलिं बद्ध्वा शिरः विनमय्य स्थितं गुहं भगवान् कथम् अभिसरति इव। दूरादुपस्थिततो निषाधाधिपतिं दृष्ट्वा दूरादुपस्थितं सह सौमित्रिणा रामः समागच्छत् गुहेनः इति श्लोकः। सौमित्रिमपि हस्ते गृहीत्वा भगवान् धावित्वा गुहनिकटम् आगत्य हस्तयोः तं गृहीत्वा आलिङ्गति। इयमेव महती कृपा। इन्नरुळ् सुरन्त् इति सूरिणा उक्तं परकालसूरिणा महतीं कृपां भवान् कृतवान्, गुहस्वामिने महतीं कृपां कृतवान्। एतावता भगवतः कृपा प्रसरः अवरुद्धः इति न मन्तव्यम्, इतोपि कृपां कृतवान्। भगवान् वदति अयं लक्ष्मणः इति परिचायनं न कारणीयं, पूर्वमेव जानाति। सीतां देवीं परिचाययति। इदानीं वनवासिने अस्मै देव्याः भगवत्याः सीतायाः परिचयदानम् आवश्यकं वा? परन्तु भगवान् परिचाययति। इमां पश्य हे गुह, इमां पश्य, इमां जानासि वा? इयं जनकराजनन्दिनी इति न परिचाययति, इयम् इक्ष्वाकुकुलवधूः इत्यपि न परिचाययति,
इयं दशरथस्नुषा इत्यपि न परिचय, इयं मम धर्मपत्नी इत्यपि न परिचायति, किं वदति? हे गुह, पश्य इमाम्, इयं भवतः सखी इति वदति भगवान्। माळे मान् मडनोक्कि उन्तोषि, भवदीया सखी आगता वर्तते, इमां पश्य इति वदति भगवान्। गुहस्वामी भगवता उक्तमिति कृत्वा नेत्रे समुत्थाप्य देवीं पश्यति वा न, स्वस्य उभेपि नेत्रे नीचैः कुर्वन् अश्रुधाराभिः भूमिं सिञ्चन् वर्तते गुहस्वामी। ईदृशी कृपा भगवतीं देवीं मम सखीं कथयति भगवान्। पश्य इमां पश्य, कथं नीचैः पश्यसि, इयं मृगनयनी वर्तते, माळे मान् मडनोक्ये, मृगशिशोरिव मुग्धे अस्याः अक्षिणी वर्तते इति अहं चिन्तयामि। त्वं सम्यक् जानासि, मृगपरिचयः तव अधिकः वर्तते, त्वं वने एव वससि, अतः अस्याः नयने मृगस्य नयने इव स्तो वा न वा इति त्वमेव परीक्षस्व इति भगवान् वदति। परन्तु गुहस्वामी नीचैः एव नयने कुर्वन् तिष्ठति। ततः परं एतावता भगवतः कृपा समाप्ता वा इत्यपि न, इतोपि कृपा वर्तते, भगवतः कृपा वर्तते। भगवान् इदानीं कथयति, हे लक्ष्मण, उम्बि इयम्बि यन्नोळिन्दिलै, लक्ष्मण, अयं गुहः मम भ्राता, तव भ्राता इति वदति। कः अर्थः? तत्र कम्बरामायणे उक्तं, भगवतः इदं वचनं, रामचन्द्रस्य इदं वचनं कम्बरामायणसारं। गुहेन साकं वयं 5 सञ्जाताः, एतावत्पर्यन्तं 4 भ्राताः आस्म, इतः परं वयं 5 भ्रातरः स्मः इति भगवद्वचनं वर्तते। तत्र राम लक्ष्मण भरत शत्रुघ्न गुहाः इति कम्बरामायणशैली सा, परन्तु परकालसूरेः शैली ततो भिन्ना। परकालसूरिः अन्यथैव वर्णयति। लोके क्रमः कथं, रामः अनन्तरं भरतः अनन्तरं लक्ष्मणः अनन्तरं शत्रुघ्नः इति क्रमः। परन्तु रामलक्ष्मणयोः अत्यन्तसंयोगाधिक्यात्, लक्ष्मणस्य रामकैङ्कर्ये रामशेषत्वाचरणे प्रावण्याधिक्यात् सर्वैरपि लोकैः रामलक्ष्मणभरतशत्रुघ्न इत्येव क्रमः आद्रियते। यद्यपि क्रमः रामभरतलक्ष्मणशत्रुघ्नः इति क्रमः, परन्तु लोकेन आद्रियमाणस्तु क्रमः रामलक्ष्मणभरतशत्रुघ्न इति। अतः लक्ष्मणस्वामी एव कथं कीर्त्यते, रामस्य दक्षिणो बाहुः बहिः प्राण इवश्चरः इति। रामस्य सञ्चरन् बहिः सञ्चरन् अयं प्राणः लक्ष्मणः इति। अतः रामलक्ष्मण इत्येव क्रमः। परन्तु अत्र इदानीं भगवान् किं कथयति, मम भ्राता अयं गुहः, तव भ्राता इति। कः अर्थः? भगवान् गुहस्वामिनं स्वहस्तेन आकृष्य स्वनिकटं संस्थाप्य, इदानीं क्रमः रामलक्ष्मणभरतशत्रुघ्न इति नास्ति, रामगुहलक्ष्मणभरतशत्रुघ्न इति इदानीं क्रमः इति भगवान् कथयति एव। गुहं तथा भगवान् आत्मसात् करोति, मम भ्राता इत्येव, रघुकुले समुत्पन्नः अयम् इत्येव व्यवहरति भगवान्। इतः परम् एतावता भगवतः कृपा समाप्ता वा न, इतोपि न समाप्ता। इतोपि भगवान् स्वकीयां कृपां प्रदर्शयति, स्वकीयां करुणां प्रवाहयति। भगवान् किं कथयति तं, तोषन्नीयनक्, मया वितथमेव उक्तं, हे गुह, त्वं मम भ्राता असि इति। त्वं मम भ्राता नासि, अनुजः नासि। कुतः? अनुजश्चेत् त्वं मम पृष्ठतः एव माम् अनुसरेः, परन्तु त्वामहं मत्पृष्ठगामिनं कर्तुं नोत्सहे। त्वं मम स्कन्धेन स्कन्धं संयोज्य सञ्चरन् मह्यं रोचसे, अतः त्वं मम मित्रमणिः, त्वं मम सखा, मत्तुल्यः सखा। यतः अनुजः अग्रजापेक्षया न्यूनः भवति, परन्तु त्वं कयापि दृष्ट्या कामपि अपेक्षां स्वीकृत्य मदपेक्षया न्यूनः इति अहं सोढुं न शक्नोमि। त्वं मम समः असि, तोषन्नी, तो त्वं मम सखा वर्तसे, मम अनुजः नासि इति भगवान् कथयति। ईदृशाः तव उक्तयः, ईदृशानि तव वचनानि। इदानीं परकालसूरिः किं कथयति, हे भगवन्, तव गुहस्वामिने
उक्तानि इमानि वचनानि संस्मृत्य संस्मृत्य स्मारं स्मारं मम मनः गलितं वर्तते, मम मनः द्रुतं वर्तते। हे मेघवर्ण, हे स्वामिन्, हे रङ्गनाथ, तव तानि वचनानि संस्मरन् अहं तव पादयोः आगतः, तव पादौ शरणं प्रपद्ये। हे रङ्गपुरे विराजमानस्वामिन् इति परकालसूरेः इयं गाथा। इयमेव गाथा वाल्मीकेः भगवतः मनसि विद्यमानां भावनां विजानन् उत्प्रेक्षमाणः अयं सूरिः इमां गाथां जगौ। एतावता किमिदानीम् उक्तं भवति? भगवतः भावना इदानीम् अस्माभिः द्रष्टव्या। भगवान् गुहं सर्वथा आत्मतुल्यमेव मेने। कीदृशीम् अपि न्यूनतां गुहे सः भगवान् न सहते। अतः लक्ष्मणहृदये किञ्चित् स्यात् भगवतः सर्वापेक्षया उत्कर्षः स्यात्। यद्यपि गुहस्वामिनः निकर्षं लक्ष्मणस्वामी न पश्येत्, तथापि भगवदुत्कर्षं तु पश्येदेव। सर्वापेक्षया गुहापेक्षया अपि भगवदुत्कर्षं तु पश्येदेव। तदपि अमर्ष्यमाणः भगवान्, तदपि न मृष्यते, अमृष्यमाणः भगवान् अहं गुहात् उत्कृष्टः नास्मि इति कथयन्निव गुहेन सह यथा पयसि पयः मिलति, क्षीरे जलं मिलति, तदपि न वक्तव्यं। यथा गङ्गाजलेन यमुनाजलं मिलति, तथा गुहेन साकं भगवान् मिलितवान्। कुत्र रामस्य कीदृशः उत्कर्षः, गुहस्य कीदृशः निकर्षः इति भक्तैः ज्ञातुमेव न पार्येत। तथा भगवता गुहेन साकं सङ्गमः कृतः इति इयं घटना। एतस्मादुपरि गुहदेवः कथयति, स्वागतं ते महाबाहो। सः किं कथयति? हे महाबाहो, स्वागतं स्वागतम्, अस्मिन् वने स्वागतं कुर्मः। महाबाहो इति सम्बोधनं करोति। भवतः बाहू महान्तौ स्तः, लम्बमानौ स्तः। कुत्रापि गर्ते पतितमपि, नरकार्हमपि जनं नीचैः पतितम्, अत्यन्तनीचगतमपि भवान् स्वबाहुना सरलतयैव सुकरतयैव उद्धर्तुं समर्थः। अतः भवान् मया सह सङ्गतः इत्यत्र मम गुणः नास्ति, मयि योग्यता नास्ति। भवान् मया सह सङ्गतः इत्यत्र कारणं भवतः एव सौशील्याख्यः गुणः। स एव गुणः भवन्तं विवशीकरोति मादृशैः सह सङ्गमे। स्वागतं ते महाबाहो, तवेयमखिलामहि वयं प्रेष्याः। भवान् भर्ता साधुराज्यं प्रसाधिनः। वयं प्रेष्याः स्मः। दासानां तत्र कोटित्रयं, दासकोटिः, दासाः भवन्ति इति वयं जानीमः, परन्तु दासेषु अपि तिस्रः कोट्यः भवन्ति। प्रथमा कोटिस्तावत् भृत्यः, प्रथमायां कोटौ विद्यमानाः भृत्याः इति उच्यन्ते। द्वितीयकोटौ विद्यमानाः किङ्कराः इति कथ्यन्ते। तृतीयकोटौ विद्यमानाः प्रेष्याः इति व्यवह्रियन्ते। इदानीं भेदः कः? भृत्यः स भवति यः भृतिं वेतनं लभते, वेतनार्थं कर्म करोति। इदं वेतनम् आवश्यकं नास्ति चेत् कर्म न करोति, सेवां न करोति, तत् त्यक्त्वा अन्यत्रैव गच्छति। अतः सः दासेषु कश्चित् भृत्यर्थमेव स्वामिना सह तस्य सम्बन्धः। यः वेतनं स्वीकृत्य कार्यं करोति भृत्यः, तस्य इदं कर्तव्यं, ड्यूटी इति उच्यते खलु, तस्य इदमेव कर्तव्यम्, अन्यत् न कर्तव्यम् इति तस्य नियमः भवति। परन्तु किङ्करस्य नियमः न भवति। किं कर्तव्यम्? इदमपि कर्तव्यं, तदपि कर्तव्यं, स्वामी यद् यत् कथयति तत्सर्वं कर्तव्यं। सः किङ्करः भवति। तदपेक्षयापि तृतीया कोटिः, तस्यां कोटौ विद्यमानः प्रेष्यः इति उच्यते। प्रेष्यः कः? स्वामी साक्षात् तेन सह वार्तां न करोति, स्वामिनः निकटमपि नागच्छति, दूरतः एव तिष्ठति। किङ्करद्वारा भृत्यद्वारा वा तम् एतत् कार्यं करोतु, तत् कार्यं करोतु, तत्र प्रेषयतु इति स्वामी आदिशति, साक्षात् नादिशति। तत्कोटौ निविष्टाः प्रेष्याः इति उच्यन्ते। इदानीं गुहदेवः वदति, वयं भवतः
भृत्याः न स्मः, तादृशी योग्यता अस्मासु नास्ति। वयं किङ्कराः अपि न स्मः, किन्तु प्रेष्यकोटौ एव वयं वर्तामहे। प्रेष्यकोटौ भवान् अस्मान् निक्षिपतु इति भगवन्तं प्रार्थयति। वयं प्रेष्याः, भवान् भर्ता, साधु राज्यं प्रसाधिनः, राज्यं च प्रसाधि, नश्च प्रसाधि, अस्मानपि प्रसाधि इति गुहदेवः कथयति। इदानीम् अस्माकं मनसि एका शङ्का उदयात्। पञ्चपातकानि प्रसिद्धानि, पञ्च उपपातकानि अपि प्रसिद्धानि। सर्वेषां नामगणनम् इदानीं मा भूत्, पापस्मरणं मा भूत्। तत्र उपपातकेषु एकम् उपपातकं वर्तते हीनप्रेष्यं हीनसख्यं हीनगेहनिषेवणम् इति। यः दुष्टः च्युतः पतितः भ्रष्टः, तेन सह सख्यं न कर्तव्यं, तस्य कार्यमपि न करणीयं, तेन सह एकस्मिन् गृहे निवासोऽपि न कर्तव्यः, अन्यथा तत्सम्बन्धमात्रेणापि उपपातकं भवति इति धर्मशास्त्रम्। इदानीं भगवान् सर्वथा हीनैः साकं व्यवहरति चेत् मर्यादा पुरुषोत्तमस्य भगवतः इयं मर्यादोल्लङ्घनं न स्याद्वा इति अस्माकं शङ्का स्यात्। तत्र एवं न मन्तव्यं। यतः सः भगवान्, सः यत्करोति स एव धर्मः। यथा भगवान् वाल्मीकिः यद्वदति तदेव सत्यं, तथैव भगवान् यत्करोति तत् स एव धर्मः। भगवान् अस्माकं कृते एव तद् उपपातकं भवति, अस्माकं कृते एव अपकर्षाय भवति। हीनसख्यं भगवतः कृते न भवति। यथा वयं पश्यामः, रोगप्रतिरोधक औषधिः येन स्वीकृता वर्तते, यः इम्यूण्ड् वर्तते, सः रोगिणां मध्ये गच्छति चेत् सः तेन रोगेण आक्रान्तः न भवति। यतः तस्मिन् रोगप्रतिरोध औषधिबलात् रोगप्रतिरोधक्षमता आगता वर्तते। येन तावत् औषधिसेवनं न कृतं, यस्मिन् रोगप्रतिरोधक्षमत्वं नास्ति, सः रोगिणां मध्ये गच्छति चेत् तेन रोगेण सह आक्रान्तः भवति। तथैव दोषवत्सु हीनेषु भगवत्सम्बन्धे सत्यपि ते दोषाः भगवन्तं न स्पृशन्ति, अस्मांस्तु पृशन्ति। अतः अस्माकं कृते एव हीनसख्यादिकम् उपपातकं भवति, भगवतः कृते उपपातकं न भवति। भगवान् पातकिषु हीनेषु गच्छति चेदपि भगवान् तानपि पवित्रीकरोति। मङ्गलानां मङ्गलं यः पावनानां च पावनं, सर्वेषामपि पावनानामपि पावनमस्ति भगवान्, अपवित्राणाम् अपि पावनं वर्तते भगवान्। अतः भगवती हीनसख्येन दोषः नागच्छति इति गुहस्वामिनः चरितव्याजेन भगवतः यः सौशील्याख्यगुणः, तथैव भगवान् सर्वत्र व्यवहरति। यत्र भगवान् भक्तस्य हृदयं पश्यति, अयं सर्वथा अहङ्कारशून्यः इति। अहं मदाभावे भगवान् अपि तेन साकं तथैव व्यवहरति। यथा कृष्णावतारे गोपैः सह, गोपीभिः सह, कुब्जया सह, अर्जुनेन सह, पाण्डवैः सह भगवतः निरन्ध्रव्यवहारः यथा कृष्णावतारे, तदपेक्षयापि श्रीरामावतारे गुहस्वामिना साकं भगवतः यः व्यवहारः सः नितरां विलक्षणः। भगवतः अस्य गुणस्य अनुभवः अद्य कृतः। इतरे गुणाः यथावकाशम् अपरेषु दिवसेषु कुर्मः इत्युक्त्वा सर्वान् भवतः श्रोतॄन् पुनः पुनः अभिनन्द्य यथायथं प्रणम्य विरमामि। धन्यवादाः।